श्रीगुरुभ्यो नमः। हरि ओम्। ॐ गणनां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिश्चेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धेनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरि ओम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दुष्टवागुंसस्तनूभिः देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्तिरस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति न बृहस्पतिर्दधातु। ओम शांति शांति शांति। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रथं भज्मि सत्यं वच्मि अवक्त्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पथानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों गणाधीं पूर्वमुच्चार्य वर्णाधीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम् रकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमन्कुशधारिणं वरदं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शिष्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ हर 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 ओम
नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शंखाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गौल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ठ्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् संच मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे बद्धं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रेरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुधिनं च मे ओम शांति शांति शांतिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः यदक्षरपदभ्रष्टं मात्राहीनं तयद्भवेत् तत्सर्वं संयतां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्त्वसाईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मयः दासोऽयमिति मामत्वा समस्त्वसाईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरः हरिः ओम तत्सत् साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम शरणं परमपावनं सत्यसायिनं गजाननं गणेश शरणं परमपावनं सत्यसायिनं गजाननं गणेश शरणं परमपावनं सत्यसायिनं गजाननं भव
नित्यस्मरणं परमपावनं सत्यसायिनं गजाननम् गुरुचरणं परमपावनं सत्यसायिनं गजाननम् भवभयहरणं परमपावनं सत्यसायिनं गजाननम् परमपावनं सत्यसायिनं गजाननम् भवभयहरणं परमपावनं सत्यसायिनं गजाननम् परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननम् गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरा गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरा बाबा मेरे बाबा माता पिता गुरु साई गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा बाबा मेरे बाबा माता पिता गुरु साई गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा ओम शिव शिव ओम शिव हरि ओम शिव शिव ओम शिव हरि ओम गुरु विष्णु गुरुदेवो महेश्वरा त्रिलोकपालिनी जगदीश्वरी त्रिलोकपालिनी जगदीश्वरी सदानन्दरूपिणि साईश्वरी त्रिलोकपालिनी जगदीश्वरी कारुण्यलावण्य कादम्बरी
शंकर सांब सदा शिव शंभो शंकरा नायका परमेशा पाहि शंकर सांब सदा शिव शंभो शंकरा शंभो शंकर सांब सदा शिव शंभो शंकरा शिव शंभो शंकरा नायका परमेशा पाहि नायका परमेशा पाहि शंकर सांब सदा शिव शंभो शंकरा शंभो शंकर सांब सदा शिव शंभो शंकरा शंकरा शिव शंभो शंकरा शिर्डी निवासा साई शंकरा शिर्डी निवासा साई शंकरा भक्ति निवासा साई शंकरा
ओंकारेश्वर जय शिव शंकर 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 ओंकारेश्वर साई शंकरा भक्ति निवासा साई शंकरा हर शिव शंकर भोलेना शिरडी पुरी सरकारीना भूषितांग साई चंद्रशेखरा भूषितांग साई चंद्रशेखरा भूषितांग साई चंद्रशेखरा कालने त्रिशूलधारी साई शंकरा भूषितांग साई चंद्रशेखरा साई शंकरा हर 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 शिव शंभो नटन शेखरा भक्तिवास साई देव साई शंकरा साई शंकरा साई शंकरा सत्य साई शंकरा भस्मभूषितांग साई चंद्रशेखरा आलने त्रिशूलधारी साई शंकरा भस्मभूषितांग साई चंद्रशेखरा साई शंकरा
శంకర సాయి శంకర సాయి శంకర సత్య సాయి శంకర హర హర శంభో శివ శివ శంభో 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 భూషితాంగ సాయి చంద్రశేఖర ఓం నమ శివాయ నమో నారాయణ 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 నారాయణ నమో నారాయణ ఓం నమ శివాయ నమో నారాయణ శివాయ నమో నారాయణ శాంతి శాంతి లోకా సుఖినో భవంతు సమస్త లోకా భవంతు సమస్త లోకా సుఖినో భవంతు శాంతి శాంతి शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।